अद्य विष्णुनाम विष्णुसहस्रनामस्तोत्रे सप्तदश श्लोकः वाचनं केन क्रियते अहं करोमि महोदय करोतु महोदय उपेन्द्रो वामनः प्रांशु अमोघशिशुविसूचितः अतीन्द्रिय अतीन्द्र संग्रह सर्गो धृतात्मा नियमोऽयम् उपेन्द्र वन बॉर्न एज यंगर ब्रदर ऑफ इंद्र वामन वन हु इन द फॉर्म ऑफ वामन वाज वेन बेगिंग टू बाली प्रांशु वन ऑफ ग्रेट हाइट अमोघ वन हूज एक्ट्स डू नॉट गो इन वेन शुचिहि वन हू प्यूरिफाइज दोज हू अडोर एंड प्रेज हिम ऊर्जितः वन ऑफ इन्फिनिट स्ट्रेंथ अतीन्द्रः वन हू इज सुपीरियर टू इंद्र बाय हिज इनहेरेंट एट्रिब्यूट्स लाइक ओमनीपोटेंस एंड ओमनीसियंस संग्रहः वन हू इज अ सटल फॉर्म ऑफ द यूनिवर्स टू बी क्रिएटेड सर्गः द क्रिएटर हिमसेल्फ धृतात्मा वन हू इज एवर इन हिज इनहेरेंट फॉर्म और नेचर without the transformation involved in birth and death. Niyamaha, one who appoints his creatures in particular stations. Yamaha, one who regulates all remaining within them. Dhanyavada. Dhanyam. Namanam. अर्थानां भाष्यसंग्रहः उपेन्द्रः उपेन्द्रः वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः संग्रहः सर्गः धृतात्मा नियमः यमः इति नामानि सन्ति अत्र उपेन्द्रः इति प्रायः जानीमः वयम् उपेन्द्रः इति कथम् अत्र नाम आगतम् इति उप इन्द्रः उप इत्युक्ते सामान्यतः अर्थः भवति कः अर्थः भवति उप उप इत्युक्ते समीपे उप इन्द्रः यथा अत्र किं भवति कः अर्थः कः भवति उपेन्द्रः इन्द्रस्य अनुजः उप उप इति अनु अनु इत्युक्ते तदनन्तरम् इति तदनन्तरं समीपे इन्द्रस्य अनुजः परन्तु उप इति तस्य अर्थः उपरि इति अपि अस्ति उपरि उपरि उपरिष्टात् इन्द्राद् उपरि स्थितः उपेन्द्रः इन्द्रात् यः इदानीम् अस्मिन् मन्वन्तरे इन्द्रः अस्ति तस्य नाम पुरन्दरः पुरन्दरात् उपरि स्थितः सः कः उपेन्द्रः इन्द्रस्य उपरि अस्ति तस्य गुणत्वेन अपि सामर्थ्येन तस्य उपरि तथापि इन्द्रमुपगतः तथापि इन्द्रस्य अनुजतया जातः इति उपेन्द्रः यथा उपनिषत् इति पदं वर्तते उपनिषत् इति उपनिषत् तस्य अर्थः कः भवति तत्र उपनिषत् इति पठितमस्ति प्रायः ज्ञातं सर्वैः उपनिषत् निश इत्युक्ते गमनम् अथवा उपवेशनम् इति यथा आचार्यस्य समीपे स्थित्वा उपगम्य तत्र अध्ययनं भवति इति उपनिषत् परन्तु उपरि निषत् इति तस्यापि अर्थः अस्ति उपरि निषत् उपरि श्रेष्ठस्थानं गमयति नयति अस्माकं यः अध्ययनं करोति तं श्रेष्ठस्थानं गमयति इति उपनिषत् तथापि अर्थः तथैव अत्रापि उपरि स्थितः उपेन्द्रः इन्द्रादुपरि स्थितः उपेन्द्रः तथापि इन्द्रस्य इन्द्रम् अनु इन्द्रम् उपगतः इन्द्रस्य अनुजतया जातः इति उपेन्द्रः अनन्तरम् अग्रिमं वामनः
वामनः वामनं वामनावतारं सर्वे वयं जानीमः उपेन्द्रः वामनः इति दशसु अवतारेषु अन्यतमः अवतारः अस्ति वामनः अत्र तु उपेन्द्रः आकारेणपि वामनः वामन आकारः अपि भवति लघुगात्रः इति वामनः उन्नतः अस्ति वामनः अस्ति तस्य विरुद्धपदम् उन्नतपदस्य विरुद्धपदम् अस्ति वामनः इति वामनः आकारेण वामनः लघुगात्रः परन्तु सर्वत्र व्याप्नोति लघुगात्र अपि सर्वत्र व्याप्नोति वामनः त्रिविक्रमरूपधारी सः अनन्तरं व अम इत्यपि तस्य पदच्छेदनं भवति अत्र व अम न वम् इति ज्ञानं वकारः ज्ञानस्य सङ्केतः वम् ज्ञानम् अनन्तरम् अम अम म केवलं म इत्युक्तेपि ज्ञानम् परन्तु अम अम इत्युक्ते अज्ञानम् वम् इत्युक्ते ज्ञानं तथा अम अमम् इत्युक्ते अज्ञानं च नयति नः नयति नयति इत्युक्ते गमयति वम् ज्ञानं तथा अज्ञानं कारयति अथवा गमयति तेषां तेषां यथा योग्यं सज्जनानां दुर्जनानां च ज्ञानम् अज्ञानं गमयति कारयति अज्ञानम् इत्युक्ते तत्र मोहः माया मोह इति तथा कारयति इति वामनः अनन्तरं प्रांशुः वामनः अस्ति लघुगात्रः इति वामनावतारे लघुगात्रः परन्तु प्रांशुः प्रांशुः इत्युक्ते अत्युन्नतः सर्वतः समुन्नतः इति प्रांशुः इति वयं जानीमः प्रांशुपालः इत्युक्ते प्रांशुपालः इत्युक्ते मुख्य तत्र आचार्यः भवति प्रांशुपाल इत्युक्ते प्रांशु इत्युक्ते अत्युन्नतः अत्र अत्युन्नत इति अर्थः अथवा प्रकृष्टाः अंशवः अंशुः इत्युक्ते किरणाः सूर्यस्य अपरं नाम अस्ति अंशुमान् इति किमर्थम् अंशु इत्युक्ते किरणाः प्रकृष्टाः अंशवः किरणाः अस्य अस्ति इति प्रांशुः अनन्तरम् अमोघः अमोघ इति पूर्वमपि पदमागतमस्ति इदानीं द्वितीयं पदम् अमोघः अमोघः न किञ्चिदपि मोघः तस्मिन् मोघ इत्युक्ते व्यर्थं मोघं व्यर्थं न किञ्चिदपि व्यर्थं तस्मिन् भवति व्यर्थं किमपि न भवति भक्तिः अस्मिन् व्यर्था न भवति इति अमोघः अनन्तरम् अस्य अमोघा चेष्टा इत्युक्ते तस्य क्रिया तेन कृता क्रिया न मोघा कदापि न मोघा भवति व्यर्था न भवति इति अमोघः अनन्तरं शुचिः शुचित्वं वयं जानीमः पदं सामान्यमस्ति नित्यशुद्धः शुचिः इति तस्य नाम एव अनन्तरम् ऊर्जितः ऊर्जा इत्युक्ते बलम् इति जानीमः ऊर्जा बलेन ऊर्जितः बलवत्तमः इति ऊर्जितः अनन्तरम् अतीन्द्रः अति प्लस् इन्द्रः अत्र इन्द्रः यः इन्द्रपदवीधारकः अस्ति तस्मात् इन्द्रात् तम् इन्द्रम् अतिक्रान्तः इन्द्रम् अतिगतः इति इन्द्रः अत्र अतिशब्दस्य अर्थः अतति इत्यपि भवति अतति इत्युक्ते सर्वत्र व्याप्नोति गच्छति इति अति केवलम् अतिशब्द तत्तु अव्ययम् अस्ति अतिपदम् अतति इति अति इति अव्ययवाचकपदमस्ति अव्ययपदमस्ति तत् अव्ययपद
पदत्वात् अव्ययपदवाच्यः अतिपदवाच्यः एषः इन्द्रः अपि इन्द्रः इत्युक्ते परमेश्वरः अति इन्द्रः अति इत्युक्ते बहु अथवा सर्वत्र व्याप्नोति इति अतति अति परमेश्वरः अथवा इन्द्रम् अपि अतिक्रामति इति अतीन्द्रः अनन्तरं सङ्ग्रहः सङ्ग्रहः सर्वं स्वस्य उदरे सङ्गृह्णाति सर्वं स्वस्य उदरे सङ्गृह्णाति इति सङ्ग्रहः अनन्तरं सर्वगुणानाम् एकत्र सङ्ग्रहः अयम् इति गुणाः इत्युक्ते श्रेष्ठगुणाः कल्याणादिगुणाः एव सर्वगुणानाम् एकत्र सङ्ग्रहः इति सङ्ग्रहः भक्तान् समेत्य सङ्गे समेत्य इत्युक्ते उपगत्य गृह्णाति इति सङ्ग्रहः अथवा सम्यक् गृह्णाति इति सङ्ग्रहः इति अस्माकं पूर्वम् एकस्मिन् वर्गे चर्चा आसीत् ग्रहः अथवा गृहम् इत्युक्ते किमर्थमुच्यते गृहम् इत्युक्ते अस्मान् गृह्णाति इति गृहम् गृह्णाति इत्युक्ते किम् सङ्गृह्य पालयति रक्षति इति गृहम् तथैव सङ्ग्रहः सम्यक् गृह्णाति सम्यक् भक्तान् पालयति रक्षति इति सङ्ग्रहः अनन्तरम् अपरं नाम सर्गः सर्गः इति सामान्यपदम् सर्जनात् सर्गः सर्जनात् इत्युक्ते सृष्टिं करोति सृष्टिकर्ता इति सर्गः जगत्सर्जनात् सर्गः अनन्तरं धृतात्मा धृतः आत्मा अथवा आत्मानः जीवाः अनेन धृताः अनेन धृताः इति धृतात्मा अथवा ज्ञानिभिः आत्मनि आत्मनि इत्युक्ते मनसि आत्मापदस्य नैके अर्थाः भवन्ति तत्र मनः इत्यपि एकः अर्थः ज्ञानिभिः आत्मनि मनसि धृतः इति धृतात्मा अनन्तरं नियमः नियमः यमः इति पदद्वयं स्तः पदद्वयमस्ति अत्र नियमः सर्वस्य नियमनात् नियमः अत्र नियमः यमः अनयोः भेदः कः यमनियम इति अष्टाङ्गयोगे सोपानानि सन्ति तेषु सोपानद्वयमस्ति यमनियमः यमः सामान्यतः नियमः इत्युक्ते शारीरिकव्रतानि भवन्ति यथा शौचादि शौचपूजातपादिकं यथा व्रतानि भवन्ति कर्माणि भवन्ति तत्तु नियमः सर्वस्येन नियमनात् नियमः अथवा नियमेषु शौचादि व्रतानि यानि सन्ति दैहिक कर्माणि शौचार्थम् अथवा नियमनार्थं ये नियमाः सन्ति तेषु गतः इत्युक्ते स्थित्वा प्रेरणां ददाति यच्छति इति नियमः अनन्तरं यमः अत्र नियमः इत्युक्ते जपतपादि कर्माणि नियमाः यमः इत्युक्ते मनोनिग्रहः यथा अहिंसा ब्रह्मचर्य आस्तेय इत्यादीनि अथवा इत्यादयः ये बन्धनाः सन्ति ते तत् यमः इत्युच्यते मनोनिग्रहकारक ये यानि कर्माणि सन्ति तत् यमः यमे स्थितः यमः यमेषु अहिंसादिषु स्थित्वा प्रेरयति इति यमः
अथवा याति माति च इति यमः याति इति गच्छति सर्वत्र माति इति जानाति सर्वं जानाति इति याति माति यमः अनन्तरं यमः इत्युक्ते अर्थः कः अस्ति यमः यमदेवः सर्वनियमनं करोति फलाफलं फलाफलस्य नियमनं करोति इति यमः सः परन्तु यमः इति अर्थः यथा यमजः इति वदामः यमज अथवा यमळः यमळः इत्युक्ते अर्थः कः धर्मराजः यमराजः तत्तु नियमनं करोति इति यमराजः धर्मराजः धर्मं धर्मस्य नियमनं कृत्वा फलाफलं ददाति इति यमः परन्तु यमळः अथवा यमलः इति श्रूयते किल यमलः इत्युक्ते यथा नकुलसहदेवः लवकुशः ते यमलौ यमलौ इत्युक्ते समानगर्भे जातौ समानगर्भे जातौ इति तस्य नाम अपि यमः अस्ति यमः इत्युक्ते ट्विन् यमळः समानगर्भे जातौ इति यमळः इति उच्यते तत्र अत्र नियमो यमः इति अत्रापि अवग्रहचिह्नम् इति चिन्तयित्वा अयमः इत्यपि कर्तुं शक्यते अत्र पदम् नियमोऽयमः नियमो यमः इति यम इति पृथक् पदम् अथवा अयमः अयमः इत्युक्ते तस्य यमः नास्ति यमः इत्युक्ते समानगर्भे जातः न समानगर्भे यः जायते सः सामान्यतः समानगुणः एव भवति समानगुणवान् एव भवति परन्तु अस्य समानः कोऽपि नास्ति इति अयमः इत्यपि अर्थः दीयते अत्र अस्तु रमामः अद्य सप्तदशश्लोकः समाप्तः नमस्कारः नमस्कारः महोदय धन्यवादः नमस्कारः नमस्कारः।